वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दं स्वागतं व्याहरामः। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। अद्य पञ्चदशे पत्रे लघुमञ्जूषाम् आश्रित्य प्रवृत्ते अपादानत्रैविध्यं तथा जुगुप्सेत्यादि वार्तकविचारः इत्येनम् अंशमाश्रित्य पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, अपादानस्य त्रैविध्यं, वलाहकाद् विद्योतते विद्युदित्यत्र विभक्तित्रय साधनं, घटाद्भिन्नः इत्यत्र अपादानपञ्चमी साधनं, जुगुप्सा विराम इत्यादि वार्तिकस्य लघुव्याख्यानं, मञ्जूषारीत्या वार्तिकार्थविचारः तथा वार्तिकप्रत्याख्यानप्रकारः, अन्ते पाठस्य सारः इत्येते अंशाः भवन्ति मुख्याः। अतीते पाठे अपादानम् उत्तराणि कारकाणि बाधन्ते इत्यंशम् अधिकृत्य विस्तरेण पाठः प्रवृत्तः। कारकपञ्चम्याः विभागः अर्थः इति नैयायिकमतस्य निराकरणं तत्र कृतम्। वृक्षात् त्यजति इति प्रयोगस्य वैयाकरणमतरीत्या वारणं, वृक्षात् स्पन्दते इति न प्रयोगः किन्तु वृक्षे स्पन्दते इति सप्तम्यन्तप्रयोग एव इत्येवमाद्याः अंशाः अतीते पाठे विचारिताः। अस्मिन् पाठे अपादानस्य त्रैविध्यं, वलाहकाद् विद्योतते विद्युत् इत्यत्र विभक्तित्रयसाधनं, घटाद्भिन्नः इत्यत्र अपादानपञ्चमी निरूपणं, जुगुप्सा विराम इत्यादि वार्तिकस्य लघु व्याख्यानं, नागेशमतरीत्या एतद्वार्तिकविचारः, तत्र नैयायिकमत निराकरणं, भाष्योक्तदिशा वार्तिकप्रत्याख्यानप्रकारः इत्येते अंशाः अस्मिन् पाठे विचार्यन्ते। अपादानस्य त्रैविध्यम् आदौ प्रतिपाद्यते। निर्दिष्टविषयं किञ्चित् उपात्तविषयं तथा अपेक्षितक्रियञ्चेति त्रिधापादानमुच्यते इति भर्तृहरेः कारिका। निर्दिष्टः नाम साक्षात् धातुना बोधितः विषयः निरूपकः अर्थः यस्य तत् निर्दिष्टविषयम् अपादानम् इति उच्यते। यथा वृक्षात् पतति इत्यत्र द्वितीयम् अपादानं भवति उपात्तविषयम् इति। धातुना केनचित् धात्वन्तरार्थगर्भितः विषयः यत्र बोध्यते तत् उपात्तविषयम् अपादानम् इत्यभिधीयते। नाम धात्वन्तरस्य अर्थः अंगं विशेषणं यस्य तत्। धात्वन्तरार्थे अंगं नाम गुणभूतं स्वार्थं यत्र धातुः आहा तत् उपात्तविषयम् अपादानम् इत्यर्थः। यथा वलाहकाद् विद्योतते विद्युत्। अनया रीत्या निर्दिष्टविषयम् अपादानम् उपात्तविषयम् अपादानम् इति एतावता अपादानस्य द्विविधता प्रोक्ता। इदानीम् उपात्तविषयस्य अपादानस्य उदाहरणं भवति वलाहकाद् विद्योतते विद्युत्।
अत्र नाम अस्मिन् उदाहरणे निस्सरणाङ्गे विद्योतने द्युतधातुः प्रवृत्तः। एतावता उपात्तविषयम् अपादानं सोदाहरणं जातम्। तृतीयं भवति अपादानम् अपेक्षितक्रियं चेति इति। नाम अपेक्षिता नाम धातोः अनुपादानेन आकाङ्क्षिता क्रिया यस्य तत् अपेक्षितक्रियम्। यथा उदाहरणार्थं कुतो भवान् इति प्रश्नः। नाम आगमनं मनसि निधाय सः प्रश्नं करोति। समाधानमुच्यते पाटलिपुत्रात्। वक्ता नाम समाधाता यः वर्तते सोऽपि आगमनं मनसि निधायैव उत्तरं ददाति। नाम कुतो भवान् आगतः इति प्रश्नवाक्यस्य अर्थः। यद्यपि आगतः इति पदं तत्र न प्रयुक्तं, केवलं कुतो भवान् तावदेव उक्तं, किन्तु तस्य वाक्यस्य अर्थस्तु कुतो भवान् आगतः इति। एवं समाधाता यः वर्तते अहं पाटलिपुत्रात् आगतः इति वक्तव्यं तेन, किन्तु स उक्तवान् पाटलिपुत्रात् इति। नाम समाधानवाक्येपि आगमनक्रियां मनसि निधायैव समाधानमुक्तम् इति यत्र प्रतीयते, अस्य अपादानस्य अपेक्षितक्रियम् अपादानं। कुतः इति अपेक्षितं, पाटलिपुत्रात् इति समाधानं। सम्प्रति मञ्जूषारीत्या उपात्तविषयम् अपादानं किञ्चित् परिशीलयामः। वलाहकाद् विद्योतते विद्युत् इत्यत्र विद्योततेः नाम विपूर्वकद्युतदीप्तौ इति धातोः इत्यर्थः। विभागजन्यसंयोगानुकूलक्रियारूपनिस्सरणपूर्वक विद्योतने वृत्तिः। नाम वलाहकाद् विद्योतते विद्युत् इत्यत्र विपूर्वकद्युतधातुः यः वर्तते तस्य केवलं द्योतनार्थः विभागजन्यसंयोगानुकूलक्रियारूप निस्सरणपूर्वकविद्योतनम् अर्थः। वलाहक अपादानक विभागजन्यसंयोगानुकूलक्रियोत्तरकालिकं विद्योतनम् इति बोधः। कुत्र वलाहकाद् विद्योतते इत्यत्र वलाहकात् या पञ्चमी श्रूयते, अपादाने एषा पञ्चमी, तथा च वलाहकापादानक विभागजन्यसंयोगानुकूलक्रियोत्तरकालिकं विद्योतनम् इति बोधः। इदम् उपात्तविषयम् इत्युच्यते। वलाहको नाम धूमज्योतिस्सलिलमरुतां सङ्घातः। ततः अवयवभूतज्योतिषः भेदविवक्षया विभागविवक्षणात् सः अवधिः इति मूलपङ्क्तयः मञ्जूषाकारणम्। इदानीम् एतासां पङ्क्तीनां विवरणं दीयते। अपादानम् उत्तराणि कारकाणि बाधन्ते इति सिद्धान्तः आकडाराद् एका संज्ञा इति सूत्रे भाष्ये प्रोक्तः। एतद्विषये पूर्वतनेषु पाठेषु प्रस्तुतम्। एवं स्थिते नाम अपादानम् उत्तराणि कारकाणि बाधन्ते इति सिद्धान्तः यदा वर्तते, वलाहकात् विद्योतते विद्युत्, वलाहके विद्योतते विद्युत्, वलाहको विद्योतते इति त्रिविधा विभक्तिः तत्र श्रूयते। इदानीं तत्र प्रश्नः अस्ति,
అపాదానం ఉత్తరాణి కారకాణి బాధంతే ఇది యదా నియమః అస్మాభిః ఊరీకృతః తర్హి కథంచిదపి వలాహకాత్ విద్యోతతే విద్యుతి ఇది ప్రయోగः నైవ భవితుమర్హంతి. వలాహకే తద్భవతి, వలాహకో విద్యోతతే తదపి భవితుమర్హతి. కింటు ఇమాని అధికరణాదీని అపాదానాపేక్షయా ఉత్తరాణి కారకాణి భవంతి ఇది హేతోః తైః కారకైః అపాదానస్య బాధితత్వే కథంచిదపి వలాహకాత్ ఇది పంచమ్యంతం న భవత్యేవ కింటు లోకే పంచమ్యంతం శ్రూయతే కథమిదం ఇది ప్రశ్నः కృతः. సమాధానముక్తం భోః ధాత్వర్థే ప్రకృతత్వంచ న శబ్దోపాత్తత్వం. నామ అత్ర జాగృతయా పరిశీలయామः. వలాహకాద్ విద్యోతతే విద్యుత్ ఇత్యత్ర వి ఉపసర్గపూర్వకः ధాతుః యः వర్తతే తస్య ధాతోః యः శబ్దతः అర్థः ఆయాతి స ఏవ న కించ యుగపత్ అనేకకారక వివక్షాయాం విరోధాద్ విప్రతిషేధః. పర్యాయేణ వివక్షాయాం తు నాస్తి విరోధः ఇది భాష్యకారాశయः. నామ భవదుక్తం సత్యం అపాదానం ఉత్తరాణి కారకాణి బాధంతే ఇది నియమः అస్తి. కింటు కదా అయం నియమः యుగపత్ నామ ఏకస్మిన్నేవ కాలే యదా సర్వాణి కారకాణి ప్రాప్తాని తదానీం అపాదానతాం బాధిత్వా ఇతరాణి కారకాణి ప్రవర్తంతే ఇత్యర్థः. పర్యాయేణ వివక్షాయాం తు నమ కదాచిత్ అపాదానత్వస్యైవ వివక్షా క్రియతే నత్వధికరణస్య, కదాచిత్ అధికరణత్వస్యైవ వివక్షా క్రియతే నత్వపాదానస్య. తదానీం తు నాస్తి విరోధः. నామ అపాదానకారకమపి ప్రవర్తతే, అధికారణకారకమపి ప్రవర్తతే, కర్తృకారకమపి. సర్వత్రైవ అత్ర స్వాతంత్ర్యం పారతంత్ర్యం చ వివక్షితం. అతః పారతంత్ర్యం నామ తత్తత్ లక్ష్యానుసారేణ ఏం స్వాతంత్ర్యముపై తత్తల్లక్ష్యానుసారేణ అత్ర వివక్షితం. భాష్యే తయోః పర్యాయేణ వచనం వచనాశ్రయాచ్చ సంజ్ఞా ఇతి పంక్తిः దృశ్యతే. అత్ర పంక్తౌ తయోః పర్యాయేణ వచనం ఇత్యత్ర యః వచనశబ్దः శ్రూయతే. వచనం నామ ప్రకృతే వివక్షా ఇత్యర్థः. తయోః పర్యాయేణ వివక్షా ఇత్యర్థः. నామ స్వాతంత్ర్యస్యాపి కదాచిత్ వివక్ష, పారతంత్ర్యస్యాపి వివక్ష. కథం పర్యాయేణ నతు యుగపత్. అత్ర వచనశబ్దः వివక్షావాచకः ఇతి హేతోః భాష్యవిరోధో నాస్తి. ఏవం స్థితే ఇదానీం వలాహకాద్ విద్యోతతే విద్యుత్ ఇది ప్రయోగస్య సమర్థనం అత్ర క్రియతే. వలాహకః ఇత్యుక్తే ధూమః, జ్యోతిః, సలిలం, మరుత్ ఇది చతురవయవకః. నామ చత్వారः అవయవాः యస్య సః చతురవయవకः కః వలాహకः. నామ వలాహకే ఏతే చత్వారः అవయవాः భవంతి ఇది. అత ఏవ మేఘదూతే కావ్యే కాళిదాస మహాకవినా ధూమజ్యోతి సలిలమరుతాం సన్నిపాతః క్వమేఘః ఇత్యుక్తం. స్పష్టం వాక్యం పశ్యంతు. ధూమజ్యోతి సలిలమరుతాం సన్నిపాతః ఏవ మేఘః ఇత్యుక్తం. ఏతేషాం చతుర్ణాం మధ్యే జ్యోతిరవయవస్య విద్యోతన సామర్థ్యం నామ ద్యోతన శక్తి నామ ప్రకాశన శక్తి కుత్ర వర్తతే మేఘే ఇత్యుక్తే జ్యోతిరూపః యః అవయవः వర్తతే తతః ఏవ విద్యోతనం ప్రకాశः భవతి. తత్ర అభేదక సంభేదాత్ పార్థివేన ధూమేన ఆకులీకరణాచ్చ జ్యోతిషః ప్రకాశన కర్తృత్వం న ఘటతే.
अतः समुदायस्य भेदः अवश्यम् आश्रयणीयः। नाम अवयवाः अन्ये एवम् अवयवघटितः समुदायश्च अन्यः इति समुदायस्य भेदः कस्य अपेक्षया अवयवानामपेक्षया समुदायस्य भेदः अवश्यम् आश्रयणीयः। तत्र पूर्वं किमुक्तं समुदायस्य भेदः अवश्यम् आश्रयणीयः इति। तस्मिन् भेदे पुनः द्वयी रीतिः। कथं पृथक्त्वम् इति एवं तत्र अवस्थानम् इत्यपरश्च भेदः। पृथक्त्वपक्षे विपूर्वकद्युतधातोः द्योतनमात्रं नार्थः किन्तु निस्सरणपूर्वकं विद्योतनम्। एतावता भेदे द्वैरीतिः इत्युक्तं। तत्र आद्यारीतिः यत्र समाश्रीयते तत्र वि इत्युपसर्गपूर्वकद्युतदीप्तौ इत्यस्य धातोः द्योतनमात्रं नहि अर्थः किन्तु निस्सरणपूर्वकं द्योतनम्। निस्सरणापेक्षया वलाहकस्य समुदायस्य अपादानत्वम्। अतः अत्र वलाहकः इत्युक्ते एतेषां चतुर्णां समुदायः गृह्यते। निस्सरणापेक्षया वलाहकस्य समुदायस्य अपादानत्वं नाम वलाहकात् निसृत्य प्रकाशते। नाम कः इत्युक्ते विद्युत् इत्यर्थः। निस्सरणं नाम विभागजन्य संयोगानुकूलक्रियारूपम् इत्यर्थः। एवञ्च अत्र जलेन असम्भेदात् धूमेन आकुलीकृतत्वाच्च अवयवस्य ज्योतिषः विद्योतनकर्तृत्वं सिद्ध्यति। एतादृशम् अपादानम् उपात्तविषयम् इत्युच्यते। एतावता उपात्तविषयम् अपादानम् इति पूर्वं यदुक्तं नाम त्रिविधेषु अपादानेषु अन्यतमत्वेन यदुक्तं तत्र उदाहरणमिदमेव भवति। वलाहकात् विद्योतते विद्युत्। उपात्तस्य क्रियान्तरस्य गुणभावेन प्रधानभावेन वा यत्र अपायलक्षणः विषयः भवति तत् उपात्तविषयम् इत्यर्थः। यत्र इतरधात्वर्थत्वेन प्रसिद्धोऽप्यर्थः प्रकृतधात्वर्थत्वेन स्वीकृत्य अपादानत्वमुच्यते तत् उपात्तविषयम्। नाम इतोपि स्पष्टतरम् एवं रीत्या वक्तुं शक्यते किं न उपात्तविषयमिति। यत्र इतरधात्वर्थत्वेन प्रसिद्धोऽप्यर्थः प्रकृतधात्वर्थत्वेन स्वीकृत्य अपादानत्वमुच्यते तत् उपात्तविषयम्। यथा प्रकृते निर् उपसर्गपूर्वकस्य सृ धातोः निस्सरणम् अर्थः तस्यापि धात्वर्थस्य विपूर्वकद्युतधातुवाच्यत्वेन अत्र स्वीकारः कृतः। एवञ्च भेदेन विवक्षायाम् अपादानत्वं भवति वलाहकात् इति। अत्र समुदायः एव अवधिः। नाम वलाहक इत्युक्ते पूर्वमुक्तं धूमज्योतिस्सरलमर्तां सन्निपातः। तस्मात् समुदायात् यत्र विद्युत् विद्योतते नाम कोऽर्थ इत्युक्ते पृथक् कृत्य तत्र भासते इत्यर्थः। उपात्तविषयम् अपादानम्। एतावता उपात्तविषयम् अपादानम् इत्यस्य उदाहरणमुक्तं समन्वयश्च कृतः। यदा तु तेजसः आधारत्वेन सह विवक्ष्यते तदा वलाहके विद्योतते विद्युत् इति सप्तमी। यदा तु अभेदेन विवक्षा तेजोमयत्वात् प्रकाशन सामर्थ्यम् उदकधूमादेः तत्प्रकाशप्रतिबन्धक अविवक्षणात् तदा वलाहको विद्योतते विद्युत्। एतावत्पर्यन्तं पठिते पाठे अस्मिन्नेव पाठे अपादानपञ्चम्याः सिद्धिः प्रदर्शिता।
इदानीम् अत्रैव अधिकरणे सप्तमी अपि भवति एवं कर्तरि प्रथमा च भवति इति निरूपितं नागेशोपाध्यायेन। अत्र एवं समन्वयः। एवं भेदपक्षे द्वयीरीतिः इति पूर्वमुक्तं। तत्र पृथक्त्वविवक्षायाम् अपादानत्वमुक्तं। सम्प्रति अधिकरणत्वसम्पत्तये अवस्थानपक्षः समाश्रितः। मूले यदातु इति वर्तते। यदातु इत्युक्ते प्रकृते यत्र तु इत्यर्थः। निराधारस्य तेजसः आधारता न संभवति। अवस्थितिहेतुत्वात् वलाहकः यत्र आधारत्वेन विवक्ष्यते। कस्य? विद्युतः। यत्र वलाहकः विद्युतः आधारत्वेन विवक्ष्यते तदानीं वलाहके विद्योतते विद्युत्। वलाहके विद्यमान विद्युत् विद्योतते इति अधिकरणता अत्र भवति। वैद्युताग्नेः अबिन्धनत्वात् जलपूर्णोऽप्याधारः भवत्येव इति तदर्थः। एवञ्च अत्र अवस्थानम् इति भेदः समाश्रियते। तेन धातोः भिन्नार्थकत्वम्, अतः अधिकरणतशक्तिः, तथा च वलाहके विद्योतते विद्युत् इति प्रयोगः सिद्ध्यति। एतावत् किं जातम्? अपादानत्वे वलाहकाद् विद्योतते विद्युत्, अधिकरणत्वे वलाहके विद्योतते विद्युत् इति प्रयोगद्वयं साधितम्। एवं स्थिते अवयवस्य तेजसः अवयविनि अभेदः विवक्ष्यते। नाम समुदायस्य अवयवस्य च अभेदः। यदा तु भेदः वर्तते, नाम समुदायापेक्षया अवयवस्य भेदः, तदानीम् अपादानत्वम् अधिकरणत्वम् इति संज्ञाद्वयम्। इदानीं तु नाम अवयवाविनोः अभेदे तु अवयवनिबन्धनाः व्यपदेशाः समुदायम् अनुपतन्ति। यथा किसलयितम् उपवनम् इति। किं नाम उपवनम् इत्युक्ते वृक्षसमुदायः उपवनम् इत्युच्यते। वृक्षसमुदायः नाम किसलयितुं, नाम अवयवानां वृक्षाणां किसलवयवत्वे तत्समुदायस्य तत्त्वव्यपदेशः तत्र आश्रितः। तद्वत् वलाहको विद्योतते विद्युत् इत्यत्रापि अवयवस्य तेजसः अवयविनि अभेदः विवक्ष्यते। तेन वलाहको विद्योतते विद्युत् इति प्रयोगः सिद्ध्यति। उदकसंभेदात् धूमेन पार्थिवेन आकुलीकरणाच्च कथं प्रकाशन सामर्थ्यम् इति प्रश्नः इदानीम् आयाति। भोः, उदकसंभेदात् धूमेन पार्थिवेन आकुलीकरणाच्च, यतोहि पार्थिवेन धूमेन आकुलीकरणम् अत्र वर्तते, एवं उदकसंभेदः तत्र वर्तते। तर्हि कथं प्रकाशन सामर्थ्यं? नाम भवद्भिः किमुक्तं? वलाहको विद्योतते विद्युत्, प्रथमा विभक्त्यन्त प्रयोगः प्रदर्शितः। किन्तु धूमेन पार्थिवेन आकुलीकरणात् उदकसंभेदाच्च कथं प्रकाशन सामर्थ्यम् इति। तत्र उच्यते वलाहकस्य स्वच्छत्वात् तत्रत्य तेजसः प्रकाशने नास्ति किञ्चित् प्रतिबन्धकम् इति। वलाहः कीदृशः वर्तते इत्युक्ते स्वच्छतया वर्तते। तेन तत्र यत् तेजः तस्य तेजसः प्रकाशने प्रतिबन्धकं किञ्चिदपि नास्ति इति हेतोः अवश्यं, नाम उदकसंभेदो वा पार्थिवेन आकुलीकरणं वा इत्यादि प्रतिबन्धकं किमपि नास्ति इति हेतोः कर्तृत्वशक्तिः भवति। यदा कर्तृत्वशक्तिः
वलाहको विद्योतते विद्युत् इति प्रयोगः सिद्ध्यत्येव। एवञ्च अवयव अवयविनोः भेदः अभेदः इति द्वयी गतिः। तत्र अभेदपक्षे केवलं द्योतनमेव धात्वर्थः समुदायः कर्ता। तत्र वलाहको विद्योतते विद्युत् इति प्रयोगः सिद्ध्यति। पृथक्त्वे निस्सरणपूर्वकं विद्योतनं धात्वर्थः तदा वलाहकः अपादानं तेन पंचम्यां वलाहकात् विद्योतते विद्युत्। आधारभावे स्थितिपूर्वकं विद्योतनं धात्वर्थः तदा वलाहकः अधिकरणं भवति तेन सप्तम्यां वलाहके विद्योतते विद्युत्। इत्येवं रीत्या विभक्तित्रयस्याप्यत्र साधुत्वं वर्तते। प्रकृते अस्माकं विवक्षितं तु अपादानस्य त्रैविध्यं तत्र उपात्तविषयम् अपादानं कीदृशं भवति इत्येतावता निरूपितम्। अत्र भर्तृहरेः वचनं प्रमाणतया स्वीकर्तुं शक्यते। कथम् इत्युक्ते भेदाभेदौ पृथग्भावः स्थितिश्चेति विरोधिनः युगपन्न विवक्ष्यन्ते सर्वे धर्मा वलाहके। वलाहके एते सर्वेपि धर्माः सन्ति। कथं भेदः अभेदः पृथग्भावः स्थितिश्च नाम विरोधिनः धर्माः परस्परम् अत्र विरोधिनोऽपि सन्ति, किन्तु एतेषां विरुद्धानां धर्माणां युगपद्विवक्षा नास्ति, किन्तु एकैकशः यत्र अधिकरणत्वेन विवक्षा तदानीं वलाहके विद्योतते विद्युत्। यत्र अपादानत्वेन विवक्षा वलाहकात् विद्योतते विद्युत्। यदा कर्तृत्वेन विवक्षा तदानीं वलाहको विद्योतते। इत्येवं रीत्या सर्वेपि धर्माः इत्युक्ते अपादानत्व अधिकरणत्व कर्तृत्वरूपधर्माः सर्वेपि वलाहके सन्ति। अतः विभक्तित्रयघटितप्रयोगः साधुरेव इति भर्तृहरेरपि अत्र अनुमतिः वर्तते। एतावता उपात्तविषयम् अपादानम् अधिकृत्य विचारः सम्पन्नः। सम्प्रति अपेक्षितक्रियम् अपादानम् तत्र विवरणं दीयते मञ्जूषाकारैः। यदा तु प्रत्यक्षसिद्धम् आगमनं मनसि निधाय कुतो भवान् इति प्रश्ने पाटलिपुत्रात् इति उत्तरयति तत्र आकाङ्क्षावादोक्तरीत्या वाक्येकदेशन्यायेन बोधः। अयमाशयः त्रिविधस्य अपादानस्य मध्ये किं नाम अपेक्षितक्रियम् अपादानम् इति। वस्तुतः उपोद्घातकथनसमये इदं संग्रहेण उक्तं, किन्तु सम्प्रति मञ्जूषाकाराणां पङ्क्तयः अस्माभिः विवर्यन्ते। प्रश्ने इति पङ्क्तौ वर्तते मञ्जूषायां, नाम कुतो भवान् आगतः इति क्रियागर्भिते प्रश्ने इति। समाधानं किमुक्तं? पाटलिपुत्रादागतः इति क्रियागर्भितं समाधानम्। एतावता प्रश्ने समाधाने च क्रियावाचकः शब्दः नास्ति, तर्हि वाक्येकदेशेन अत्र बोधः इति। वाक्येकदेशन्यायविषये पूर्वम् असकृत् आगतं। यथा पिण्डीं प्रवेशय, पिण्डीं तावता अलं प्रवेश इत्यर्थः। नाम सम्पूर्णे वाक्ये प्रयोक्तव्ये यत्र वाक्यस्य एकदेशः प्रयुज्यते चेत् तेनाप्यर्थबोधो भवति इत्यर्थः। यथा क्वचित् द्वारं पिहितं वर्तते, तत्र कश्चन वदति द्वारम् इति, नाम द्वारं पिहितं चेत् उद्घाटय इत्यर्थः। यदा उद्घाटितं वर्तते तदानीं तं पुरुषं दृष्ट्वा द्वारम् इति वदति, नाम पिधेहि इत्यर्थः। नाम द्वारं पिधेहि इति सम्पूर्णे वाक्ये प्रयोक्तव्ये
द्वारम् इत्येकदेशमात्रप्रयोगेणापि यथा बोधो जायते तद्रीत्या प्रकृतेऽपि कुतो भवान् आगतः इति सम्पूर्णे वाक्ये प्रयोक्तव्ये आगतः इति पदं परित्यज्य केवलं कुतो भवान् इत्युक्ते बोधो जायते। एवं पाटलिपुत्रात् आगतोऽस्मि इति सम्पूर्णे वाक्ये प्रयोक्तव्ये केवलं पाटलिपुत्रात् इत्यनेनापि बोधो जायते वाक्येकदेश न्यायेन। नाम वाक्यशक्ति महिम्ना लब्धां क्रियाम् आदाय यत्र अपादानमुच्यते तस्य अपादानस्य अपेक्षितक्रियम् अपादानम् इत्यर्थः। एवं स्थिते द्वितीयम् अपादानम् एतावता सम्पन्नं। तृतीयम् अपादानम् इदानीम् उच्यते निर्दिष्टविषयम्। वृक्षात् पतति इति तु निर्दिष्टविषयम् अपादानम्। निर्दिष्टः इत्युक्ते साक्षात् धातुना बोधितः अर्थात् स्ववाच्यत्वेन प्रसिद्धः विषयः निरूपकः अर्थः नाम पतनक्रियादिरूपः अर्थः यस्य तत् निर्दिष्टविषयम्। यथा वृक्षात् पतति इत्यत्र निर्दिष्टविषयम् अपादानं प्रतीयते। अनया रीत्या लघुमञ्जूषायां श्रीमता नागेशोपाध्यायेन आदौ उपात्तविषयं तदनन्तरम् अपेक्षितक्रियं ततः पश्चात् निर्दिष्टविषयम् इति त्रिविधम् अपादानं सुस्पष्टं निरूपितम्। एवं स्थिते घटात् भिन्नः इत्यादावपि अनेनैव अपादानम्। सूत्रे अपाय शब्देन भेदस्यापि ग्रहणं पंचमी विभक्ते इत्यत्र विभक्त शब्देन इव तन्मूलक संबंध विवक्षायां घटीयो भेदः इत्यपि भिदर् विदारणे इत्यत्र भेदज्ञान विषयत्वमपि विदारणम् एकत्वेन गृहीतस्य तथा बोधे बुद्धिविदारणस्य तत्रापि सत्वात् इति अन्यत्र विस्तरः इति। अत्र नागेशोपाध्यायः घटात् भिन्नः इत्यत्र या पंचमी विभक्ति श्रूयते इयं पंचमी विभक्तिः अपादाने पंचमी इति निर्धारयितुं प्रयतते। नाम केषाञ्चिन्मते तु अन्यारादितरर्थे दिक्शब्दाञ्चूत्रपदाजाहियुक्ते इति सूत्रेण अत्र घटशब्दात् पंचमी विभक्तिः इति। अयं किं वदति नेयम् उपपदविभक्तिः किन्तु अपादानकारकनिमित्तिका पंचमी इति वदति। तत्र इदानीं पंक्तीनाम् अर्थं द्रक्ष्यामः। अन्यारात् इति सूत्रे अन्य इति शब्देन अर्थग्रहणं पूर्वमुक्तम्। अन्यारादितरर्थे दिक्शब्दान्तरोत्तरपदाजाहियुक्ते इति सूत्रम्। अन्य आरात् इतर ऋते दिक्शब्द अंचूत्रपद आचु आहि इति नाम आचु आहि प्रत्ययो एतेषां योगे पंचमी विभक्तिर्भवति। तेन घटात् भिन्नः पटः इत्यादौ नाम अन्य इति शब्देन केवलम् अन्य इति आनुपूर्वे न अन्यार्थकः यः यः शब्दः अस्ति इत्युक्ते भिन्नः इत्यप्यन्यार्थक इति हेतोः तत्र पंचमी विभक्तिर्भवति इति। घटात् भिन्नः इत्यत्रापि तेन सूत्रेण पंचमी सूत्रे इतरग्रहणं स्पष्टार्थम् इति तेषाम् आशयः। किन्तु अन्य इति स्वरूपग्रहणमेव अन्य इति केवलम् आनुपूर्व्याः एव ग्रहणं भवति अर्थस्य ग्रहणं नास्ति। घटात् भिन्नः पटः इत्यत्र पंचमी कथम् इत्युक्ते अपादानतानिमित्तिका एषा पंचमी ध्रुवोपायपादानसूत्रेण अत्र अपादानतां संसाध्य तद्वारा एव पंचमी विभक्ति साधनीया इति नागेशोपाध्यायस्य आशयः। अत्र प्रश्नः भोः वृक्षात् पर्णं पतति इत्युक्ते आदौ वृक्षपर्णयोः संयोगः आसीत्। केनचित् कारणेन वृक्षात् पर्णं विभक्तम् अतः ध्रुवं यः पदार्थः वृक्षः तत्र अपादानत्वम् उक्तम्।
तेन पंचमीविभक्तिः तत्र साधिता प्रकृते कथम् इति वृक्ष कुत्र घटात् भिन्नः पटः इत्यत्र न हि घटपटौ संयुक्तौ यदि संयुक्तौ स्यातां तर्हि विश्लेषः सति विश्लेषे तेन सूत्रेण अपादानता अत्र तथा नास्ति किल इति चेत् तस्मिन् सूत्रे नाम ध्रुवोपाये पादानमिति सूत्रे अपायः इति शब्देन यथा विभागः गृह्यते एवं अपायो नाम भेदः इत्यर्थोऽपि स्वीकर्तव्यः। अत्र दृष्टान्तः दीयते यथा पंचमी विभक्ति इति सूत्रे विभागः इति शब्देन भेदस्यापग्रहणं तथा च अपादानसंज्ञानिमित्तिका पंचमी प्रकृते भवति घटात् भिन्नः पटः इत्यत्र। पुनः आक्षेपः भवति अपाय शब्देन भेदस्यापि ग्रहणे अपादानत्वं न सिद्ध्यत्येव। भवता किमुक्तम् अपाय शब्देन भेदस्यापि ग्रहणं तेन अपादानत्वं सिद्ध्यति न कुतः इत्युक्ते जागृते श्रूयतां नदी कूलं भिनत्ति इति वर्तते। भिनत्ति इत्युक्ते भिदिर्विदारणे नाम भिदिर् धातोः अर्थः कः इत्युक्ते द्विधा भवनानुकूलो व्यापारः भिदिर्धात्वर्थः। विदारणम् अत्र न प्रतीयते यथा नदीकूलं भिनत्ति इत्यत्र द्विधा भवनानुकूल व्यापारः प्रतीयते प्रकृते घटात् भिन्नः पटः इत्यत्र तादृश द्विधा भवनानुकूल व्यापारः नास्ति किल तर्हि कथम् अपादानं पुनः शंका अवशिष्टा। तत्र उच्यते विदारणं नाम न केवलं द्विधा भवनं भोः अपितु भेदज्ञान विषयत्वं। भवता यथा नदीकूलं भिनत्ति तद् विदारणं सत्यं किन्तु तावदेव न द्विधा भवनं भेदज्ञान विषयत्वमपि विदारणम्। इदानीं समन्वयं कुर्मः। भेदः इत्युक्ते घटपटयोः भेदः तद्विषयकं ज्ञानम् इत्युक्ते घटः पटात् भिन्नः अथवा पटः घटात् भिन्नः इति तद्विषयत्वं पटादौ एकत्वेन गृहीतस्य नाम ज्ञातस्य नाम घटपटयोः समुदायः एकत्वेन ज्ञातः घटपटादि वस्तुजातस्य तथा बोधे इत्युक्ते भेदज्ञान विषयत्वेन बोधे अपादानत्वं सिद्ध्यति तत्र विदारणमित्युच्यते। बुद्धिविदारणस्य इत्युक्ते बुद्धिपरिकल्पित विदारणस्य नाम भेदस्य तत्रापि घटात् भिन्नः पटः इत्यत्रापि अतः बुद्धिविदारणं भेद बुद्धिविषयत्वं घटात् भिन्नः पटः इत्यादौ आदिपदेन घटात् भेदः इत्यत्रापि अपादाने पंचमी अन्य शब्दस्य क्रिया वाचित्वाभावेन तद्योगे अन्यारात् इति न पंचमी। एतावता अपादानस्य त्रैविध्यं घटात् भिन्नः पटः इत्यत्रापि अपादाने पंचमी एव वक्तव्या न तु अन्याराद् इत्यादिना सूत्रेण उपपद विभक्तिः भवितुम् अर्हति इति निरूपितम्। तदनन्तरं जुगुप्सा विराम प्रमादार्थानोपसंख्यानम् इति वार्तिकम् आदौ तस्य वार्तिकस्य लघु व्याख्यानं क्रियते। जुगुप्सा च विरामश्च प्रमादश्च जुगुप्सा विराम प्रमादाः जुगुप्सा विराम प्रमादानाम् अर्थाः जुगुप्सा विराम प्रमादार्थाः द्वन्द्वान्ते श्रूयमाणं प्रत्येकमपि सम्बद्धेति न्यायः। तथा च जुगुप्सार्थकानां विरामार्थकानां प्रमादार्थकानां च धातूनां योगे अपादान संज्ञा भवति इति वार्तिकस्य अर्थः। अत्र जुगुप्सा नाम निंदा विरामः नाम विरतिः प्रमादः नाम अनवधानता। संयोगपूर्वकः विश्लेषः विभागः सः अत्र नास्ति। इदानीम् अस्य वार्तिकस्य का आवश्यकता इत्युक्ते वृक्षात् पर्णं पतति इत्यादौ संयोगपूर्वकः विश्लेषः वर्तते। प्रकृते तु तन्नास्ति इति हेतोः नाम अस्य वार्तिकस्य यानि उदाहरणानि तत्र सः विभागः नास्ति इति हेतोः सूत्रेण अपादान संज्ञा न सिद्ध्यति इति वार्तिकमारब्धम्। जुगुप्सादीनां यद्विषयकत्वेन विवक्षा तत् अपादानम् इत्यर्थः। यथा पापात् जुगुप्सते पापात् विरमति
धर्मात् प्रमाद्यते तत्र क्रमेण जुगुप्सते इति जुगुप्सार्थकः धातुः विरमति विरत्यर्थकः धातुः प्रमाद्यति इति प्रमादार्थकः धातुः वर्तते इति हेतोः एतेषां सन्निधानेन अत्र अपादानत्वात् पंचमीविभक्तिः प्रवर्तते। अधर्मा जुगुप्सते अत्र अनिष्ट साधनता ज्ञान रूपा निंदा जुगुप्सतेरर्थः विषयता पंचम्यर्थः जुगुप्सा विराम प्रमादार्थानुपसंख्यानमिति वार्तिकात् अनिष्ट साधनता ज्ञान पूर्वकं ततो निवर्तते इत्यर्थः इति भाष्यकृन् मतं तेन ध्रुवोपाये अपादानम् इत्येव अपादानत्वमाश्रित्य प्रत्याख्यानात् एतावत्पर्यन्तं वार्तिकस्य यः अर्थः उक्तः यानि च उदाहरणानि प्रोक्तानि इदं सर्वं सत्यं किन्तु वार्तिकं विना अपि सूत्रेणैव अपादानत्वद्वारा पंचमीविभक्तिः साधयितुं शक्यते इति हेतोः इदं वार्तिकं भाष्यकृता भगवता प्रत्याख्यातम् इति मञ्जूषाकारैः निरूपितं। यथा जुगुप्सते गुपूरक्षणे इति धातुः गुप् तिज् किद्भ्यः सन् इति सूत्रेण सन् प्रत्ययः सति सन् प्रत्ययः गुपेर निन्दायाम् इति वचनानुसारेण निन्दा विषये अयं सन् प्रत्ययः अत्र निन्दा नाम दोषाविष्करणमित्यर्थः न किन्तु अनिष्ट साधनता ज्ञानम् इत्यर्थः अनिष्टं नाम पापं तन्मूलकं दुःखं वार्तिकेन अपादानत्वे सति पंचमी इति वस्तुतः वार्तिकाराणाम् आशयः। इह तावत् भाष्यकारैः एवं रीत्या उक्तम् इह तावत् अधर्मात् जुगुप्सते अधर्माद् बीभत्सते य एष मनुष्यः प्रेक्षापूर्वकारी स पश्यति दुःखो अधर्मः न अनेन कृत्यमस्ति सबुद्ध्या सम्प्राप्य निवर्तते तेन ध्रुवोपाये पादानमित्येव सिद्धम् इति। नाम अत्र अधर्माद् बीभत्सते अधर्माद् जुगुप्सते इति पंचमी विभक्ति साधनार्थं नाम अपादान संज्ञा द्वारा पंचमी साधनार्थं वार्तिकस्य आवश्यकता नास्ति। कुतः य एष मनुष्यः यः कोऽपि भवतु प्रेक्षापूर्वकारी नाम बुद्ध्या कार्यं करोति बुद्ध्या आलोच्य कार्यं करोति सः पश्यति नाम विचारयति किमिति दुःखो अधर्मः नाम अधर्मः सर्वदापि दुःखः इत्युक्ते दुःखजनकः इत्यर्थः वस्तुतः दुःखशब्दः क्लीबेय भवति अत्र दुःखम् अस्यास्ति दुःखः इति हर्षाद्यजन्त रूपं न अनेन कृत्यमस्ति अतः तादृश दुःखस्य हेतुर्भवति अधर्म इति हेतोः न अनेन अधर्मेण कृत्यमस्ति इति हेतोः सः बुद्ध्या सम्प्राप्य आदौ बुद्धिः अधर्मे गच्छति किन्तु बुद्ध्या सम्प्राप्य ततो निवर्तते। तथा च यथा वृक्षात् पर्णं पतति इत्यत्र वास्तवः संयोगः वास्तवः विश्लेषः वर्तते प्रकृते तु आरोपितः नाम बौद्धः संयोगः बौद्धः विभागः इति निवर्तनादिकं बौद्धम् इत्थमत्र वार्तिकं भगवता प्रत्याख्यातम्। एवमेव धर्माद् विरमति इत्यत्र प्रागभाव साधारण कृत्य भावानुकूलो व्यापारः विरमतेरर्थः स च व्यापारः धर्म विषयोपेक्षा विशेष एव तदुक्तं भाष्ये य एष मनुष्यो नास्तिक बुद्धिर्भवति स पश्यति नेदं किंचित् धर्मो नाम नयनं करिष्यामि इति स बुद्ध्या प्राप्य ततो निवर्तते तेन हि कदापि धर्म अनाचरणेऽपि तथा प्रयोगः। नाम एवमेव अग्रे धर्मात् प्रमाद्यति अत्र अनिष्ट साधने वस्तुनि समान देशत्व समान कालत्व उभय संबंधेन अधिकार विशिष्ट इष्ट साधनत्व ज्ञानम अनिष्ट साधनत्व ज्ञानम वा धात्वर्थः पंचम्यर्थः विषयत्वं ज्ञानान्वयी जुगुप्सादीनां यद्विषयकत्वे वक्षा तत् अपादानं तत्पूर्वक निवृत्ति पर्यन्तं धात्वर्थ इति भाष्यकाराणां मतम्। अत्र प्रमाद्यते प्र उपसर्गपूर्वकमदीहर्ष इत्यस्मात् धातोः लट् लकारे दिवादिभ्यः सूत्रेण शन्विकरणे शमाम् अष्टानां दीर्घस्यनि इति सूत्रेण अत्र दीर्घे कृते सति माद्यति अत्र नाम मूले अत्र इत्युक्ते उदाहरणे इष्टसाधने स्वर्गादि इष्टसाधनं भूते वस्तुनि द्रव्यगुणक्रियारूपे धर्मादौ वस्तुनि इदम् इष्टसाधनं न भवति इत्याकारकं ज्ञानं धात्वर्थः। एवं स्थिते चैत्रः नगरे पापात् जुगुप्सते इत्यादिषु वाक्येषु नगरादीनाम् अपादानत्वं तु न जुगुप्सादीनां यद्वस्तु विषयकत्वेन विवक्षा तदेव अपादानत्वविवक्षणात्
పాప వస్తు విషయకత్వేన వివక్ష నతు నగర విషయకత్వేన హేతోః నగరాదీనాం అపాదాన సంజ్ఞా నాస్తి అత్ర పూర్వత్ యయేష మనుష్యః సంభిన్న బుద్ధిర్భవతి స పశ్యతి నేదం కించిత్ ధర్మో నామైతి నాస్తిక బుద్ధిః సహ తత్రాపి బుద్ధ్యా సంప్రాప్య తతో నివర్తతే ఇది హేతోః వృక్షాత్ పర్ణం పతతి ఇత్యాదావివ ప్రకృతేపి ధ్రువోపాయే పాదన సూత్రేణ అపాదాన సంజ్ఞా తన్నిమిత్తకా పంచమవిభక్తిర్భవతి ఇది హేతోః అత్ర యాని యాని ఉదాహరణాన్ని ప్రోక్తాని తత్ర సర్వత్రా పంచమవిభక్తి అపాదాన మూలికా ఏవ భవతి ఇది హేతోః ధ్రువ అపాయ బాధన సూత్రేణ అపాదానం తతః పంచమవిభక్తిరిది హేతోః ఇదం వార్తికం భగవతా భాష్యకర్తా ప్రత్యాఖ్యాతం ఏతావతా అస్య పాఠస్య సారः ఏవం రీత్యా భవతి పాఠస్య ఆదౌ ప్రస్తావన అతీత పాఠస్య ప్రస్తావన ఉపోద్ఘాతः ఇత్యుక్తే అద్యతన పాఠస్య లఘురూపాంశాः ఉపోద్ఘాతే ఉక్తాः అపాదానస్య త్రైవిధ్యం వలాహకాద్ విద్యోతది ఇత్యాది విభక్తిత్రయ సాధనం జుగుప్సా విరామ ఇత్యాది వార్తికస్య లఘు వ్యాఖ్యానం భాష్య ప్రామాణ్యేన వార్తికస్య ప్రత్యాఖ్యానం ఇత్యేవమాద్యాः అంశాः విస్తరేణ నిరూపితాः ఇతి శం.